अथ अमृणी सूक्तम्। अहं रुद्रे बिरति अष्टस्य सूक्तस्य वाक् अमृणी ऋषिः अमृणी देवता निष्ठुप् छन्दः द्वितीया जगतिः ऋः। अहं रुद्रेभिर्वसुभिश्चाराम्यः मादित्यरयितुः विश्वदैर्वैः अहं मित्रा वरुणोभा विर्भम्य हमिन्द्रागे अहमश्विनो वा अहं सोमं माहनसं विर्भ्याम्यहं त्वष्टारमुतं पूषणं भगम् अहं ददामि द्रविणं द्रविष्मते सुप्राश्ये यजमानाय सुन्वते अहं राष्ट्रीं सङ्गमनीं वसूनां चिकितुषीं प्रथमा यज्ञियानां तां मां देवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्तीं मया सो अन्नमत्तियो विपश्यति यः प्रणितियः ये शृणोत्युक्तम् अमन्तवो मां त उपच्यन्ति श्रुतिश्रुतश्रद्रिवं ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतः मानुषेभिः यं कामये तं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरा तनोमि ब्रह्मद्विषे शरवे हन्तवावो अहं जनाय समद कृणोम्यहं धावा पृथ्वी आविवेशा अहं सुवे पितरमस्य मूर्धन् मम योनिरप् स्वशन्तः समुद्रे ततो वितिष्ठे भवनानु विश्वोतामो धां वर्ष्मणोपं स्पृशामि अहमेव वातम् इव भाम्या भमाना भुवनानि विश्वां परो दिवा पर एना पृथिव्यै तावती मुहिना सम्बभूव इति अमृणी सूक्तम्।